हस्ते अक्षतपुष्पाणि गृहीत्वा मङ्गलपाठान् पठेयुः। ॐ स्वस्ति न इन्द्रो वृद्धसर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहद्स्वां मरुतः वृष्णिमातरः शुभञ्जावानो विदधे खुजगमयः अग्निर्जिह्वा मनवः सुरक्षसो विश्वे नो देव अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिजजत्राः स्थिरैरङ्गैतुष्टुवागुंसस्तनो बिर्वसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्तिदेव जत्रा नशग्राजरसं तनूनां पुत्रासो जतपितरो भवन्ति मानो मध्यरिखदार्यो गन्तोः अदितिदेवरदितिरन्तरिक्षमदितिर्माता स्वपिता स्वपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिजनित्वं माद्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि जतो जतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। माता पितृगुरुचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वाभ्यो देवीभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। एतत्कर्मप्रधानदेवताभ्यो नमः। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। विश्वेशं माधवं दुण्डीं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गंगा भवानी मणिकर्णिकां वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरु भानुं ब्रह्म विष्णुर्महेश्वर सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। मंगलमूर्तये नमः। गजाननम् अर्पणमस्तु। संकल्पः हरिः ओं हरिः ओं हरिः ओं। विष्णु विष्णु विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णु आज्ञा प्रवर्तमानस्य अद्य श्री ब्राह्मणो अहनीय द्वितीये प्रहरार्धे श्री श्वेतवाराह कल्पे वैवस्वन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तान्तर्गते काशी कुरुक्षेत्रे पुष्कर प्रयागादि नानातीर्थयुक्तकर्मभूमौ